अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्तिरूपं त्वसुराभवाय निषेदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद् भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यदस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाचवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु
चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। श्रीगणेशाय नमः। अथ महाकाल शनि मृत्युंजय स्तोत्रम् विनियोगः। ओम अस्तु श्री महाकाल शनि मृत्युंजय स्तोत्र मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायिते कीलकम् मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलाद्रिशोर्भाञ्जित दिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्यु विनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शने मृत्युञ्जय स्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणम् शनि मंत्र प्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्री शंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्मोतुण्डोचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेत् गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः
भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वैदुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वैचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोऽन्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेत् जार्वो नमः संवर्तकाय च जङ्घयोर्भावयेज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्वृक्षबाहो नमस्ते हरमन्यवे सर्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्रीक्षनाशाय मर्यमाणस्वयोगिने भावयेद्वामनाशायां हस्तक्षमधारिणे नमः त्वांश्रं नसेद्रीक्षकर्णे कृशकान्नप्रियायते स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते नेत्रयो सन्धा वायुस्सम योगं भीष्मायते नमः सौभाग्यं भावयेन्नाशा सन्धो फलासनाय च शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धो विभायते नमो निर्मांसदेहाय सुकर्माणं शिरोधरे घृतिं न्येषद्वृक्षबाहो पृष्ठे छायासुताय च तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलीमूल सन्धो कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः तत्कुर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे तज्जानो भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः
न्यसेत्तदङ्गुलीसन्धो शुभं रौद्रायते नमः न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं चर्मणि भवकर्णं भावयेद्रज्वने नमः बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मनसे आममांस प्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये दृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः त्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान् मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते वक्राय चात्रिक्रूराय नमस्ते वामदृश्यये वामहस्त नखेस्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्तदक्षनेखस्वत्यकालाय ते नमः तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका न्यसेत्केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुम्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरम् दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसी शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवा सौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकम् वेदगे वामवेदे वा जपेदर्धसहस्रकम् द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्वमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्तिरूपं त्वसुराभवाय निषेदितोऽयं ह्यधुना किल त्वया
दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणम् न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यदस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाचवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं
नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। श्रीगणेशाय नमः। अथ महाकाल शनि मृत्युंजय स्तोत्रम् विनियोगः। ओम अस्त श्री महाकाल शनि मृत्युंजय स्तोत्रम् मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं माय शक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलाद्रिशोर्भाञ्जित दिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकाल शनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितम्। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शने मृत्युञ्जय स्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणम् शनि मंत्र प्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्री शंकर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जय स्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्मोत्तुण्डोचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तुते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वेचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोऽन्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेत् जार्वो नमः संवर्तकाय च जङ्घयोर्भावये ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो
भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्व भावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्वृक्षबाहो नमस्ते हरमन्यवे सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्रिक्षनाशाय मर्यमाणस्वयोगिने भावयेद्वामनाशायां हस्तक्षमधारिणे नमः त्वांश्रं न्यसेद्रिक्षकर्णे कृशकान्नप्रियायते स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते नेत्रयोः सन्धा वायुस्सम योगं भीष्मायते नमः सौभाग्यं भावयेन्नाशा सन्धो फलासनाय च शोभनं भावयेत्कर्णे सन्धो पीण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धो विभायते नमो निर्मांसदेहाय सुकर्माणं शिरोधरे घृतिं न्येषद्रिक्षबाहो पृष्ठे छायासुताय च तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलीमूल सन्धो कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः तत्कुर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे तज्जानो भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः न्यसेत्तदङ्गुलीसन्धो शुभं रौद्रायते नमः न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं चर्मणे भवकर्णं भावयेद्रज्वने नमः बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मनसे आममांसप्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये दृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः त्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते
वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान् मुहूर्तांश्च दक्षहस्त नखे शुभावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते नमस्ते वामदृश्यये वामहस्त नखे सन्त्य वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्त दक्षनेखस्वत्यकालाय ते नमः तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेत् भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुम्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसि शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवा सौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्
जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकम् वेधगे वामवेधे वा जपेदर्धसहस्रकम् द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्वमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गतः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्तिरूपं त्वसुराभवाय निषेधितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं
तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन। गवां सत्सहस्रस्य सम्यदस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाचरणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। श्रीगणेशाय नमः। अथ महाकाल शनि मृत्युंजय स्तोत्रम् विनियोगः। ओम अस्य श्री महाकाल शनि मृत्युंजय स्तोत्रम मंत्रस्य पिप्पलादर्शी अनुष्टुप छंदो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायते कीलकम् मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलाद्रिशोर्भाञ्जित दिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक
अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं सने मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनि मन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोऽन्तं मनुनायुतं श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुस्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्वोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्मोत्तुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेत् दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेत् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वेचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वो न्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेत् जार्वो नमः संवर्तकाय च जङ्घयोर्भावयेत् ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणां न्यसेत् कालभृते नमः पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेद्रिस्त्रं नमः श्यामतराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्येषत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्येषद्वामहस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रोद्रं नमो वै बाणधारिणे पुनर्वसुं मूर्धध्व नमो वै चापधारिणे त्रिस्यं न्यसेद्वृक्षबाहो नमस्ते हरमन्यभे सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः मद्यां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च भावयेद्रिक्षनाशाय मर्यमाणस्वयोगिने भावयेद्वामनाशायां हस्तक्षमधारिणे नमः त्वांश्रं नसेद्रिक्षकर्णे क्रीशकान्नप्रियायते स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते
विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते नेत्रयो सन्धा वायुस्सम योगं भीष्मायते नमः सौभाग्यं भावयेन्नासा सन्धो फलासनाय च शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः नमः कृष्णयातिगण्डं हनुसन्धो विभायते नमो निर्मांसदेहाय सुकर्माणं शिरोधरे घृतिम्ने सदृक्षबाहो पृष्ठे छाया सुताय च तन्मूलसन्धो शूलं च न्यसेदृग्रायते नमः तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलीमूल सन्धो कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः तत्कुर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे तज्जानो भावयेत्सिद्धिं महादेहायते नमः साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः न्यसेत्तदङ्गुलीसन्धो शुभं रौद्रायते नमः न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं चर्मणि भवकर्णं भावयेद्रज्वने नमः बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे तैतिलं भावयेन्मनसे आममांस प्रियायते गरं न्यसेद्वपायां च सर्वग्रासायते नमः नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते वीर्ये विभावये दृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस रुद्रमित्र पितृवसु वारिण्येताञ्च पञ्च मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत सत्मखे विश्ववेदो विधुंस्तथा मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः त्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान् मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्ष दृश्यते वक्राय चात्रिक्रूराय नमस्ते वामदृश्यये वामहस्त नखेस्वन्त्य वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्त दक्षनेखस्वत्यकालाय ते नमः तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च न्यसेद्भीमदृशे नमः सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते
घटिका न्यसेत्केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपिन्नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुम्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः चण्डीसः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसी शोभे स्थिरात्मा विद्युतायुतुः नमन्तो मनुरित्येषः सनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकं वेदगे वामवेदे वा जपेदर्धसहस्रकं द्वितीये द्वादशे मन्दे तनवाचाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत् महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वस्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टृभ्यो व्याघ्रसर्पादितो भयं नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं
सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्।